भारतस्य संविधानं प्रस्तावना। वयं भारतस्य जनाः भारतं सम्पूर्णप्रभुत्वसम्पन्नं समाजवादिनं सम्प्रदायनिरपेक्षं लोकतन्त्रात्मकं गणराज्यं विधातुं तस्य समस्तान् नागरिकांश्च सामाजिकं आर्थिकं राजनीतिकं च न्यायः विचारस्य अभिव्यक्तेः आस्थाया धर्मस्य उपासनायाश्च स्वतन्त्रतां प्रतिष्ठायाः अवसरस्य च समताः प्रापयितुं तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकतायाः अखण्डतायाश्च सुनिश्चायिकां बन्धुतां वर्धयितुं कृतदृढसङ्कल्पाः। अस्याम् अस्मदीयायां संविधानसभायाम् अद्य ख्रीष्टीये 1949 वर्षे नवम्बर् मासस्य 26तमे दिने 2006 तमे विक्रमसंवत्सरे मार्गशीर्षे शुक्लपक्षे सप्तम्यां तिथौ एतेन इदं संविधानम् अङ्गीकृतम् अधिनियमितम् आत्मसमर्पितं च कुर्महे। जयतु संस्कृतं, जयतु भारतं। धन्यवादः।